कमलपत्राक्षः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। विष्णुः प्रसन्नवदनः, रामः राजीवलोचनः, सूर्यनारायणः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुः च। देवी हारनूपुरकिरीटकुण्डलविभूषितावयवशोभिनी अलिपूर्णरत्नचषका च। शिवः नागेन्द्रहारः भस्माङ्गरागः च। गणेशः शुक्लाम्बरधरः कोटिसूर्यसमप्रभः गजाननः च। एवं भगवतः रूपाणि वर्ण्यन्ते। व्यक्तरूपाणां वर्णनं सहजम् एव, यतः तादृशानि विवरणानि ध्याने उपकुर्वन्ति। महाभारतस्य पठनसमये एषः श्लोकः अवलोकितः। कुत आगम्यते सौते क्व चायं विहृतस्त्वया कालः कमलपत्राक्ष शंसैतत्पृच्छतो मम। महाभारतम् अनुक्रमणिका पर्व प्रथमः अध्यायः 13 श्लोकः। तदा कश्चन तार्किकः प्रश्नः मम समुत्पन्नः। मुनीनां विषये वयं शारीरिकचिन्तनं वर्णनं वा कथं करवाम, किमर्थं वा? सामान्यतया न दृश्यते अपि। अस्मिन् श्लोके कृतस्य नयनसम्बद्धवर्णनस्य प्रेरणया यत् स्फुरितं तत् अत्र लिखामि। यथा जलं पद्मपत्राणि पद्मदलानि च न क्लेदयति, तथा मुनिः संसारविकारैः अस्पृष्टः तिष्ठति। यद्यपि स्पर्शनस्य त्वचा एव सम्बन्धः, तथापि अत्र नयनं वर्णितम् अस्ति। नयनं सर्वेन्द्रियाणां प्रतिकृतिः भवति, यथा सर्वे भद्राणि पश्यन्तु इत्यत्र। सर्वे सर्वैः इन्द्रियैः भद्राणि एव अनुभवन्तु इति विवक्षा। अक्षिभ्यां दर्शनं, श्रोत्राभ्यां श्रवणं, रसनया आस्वदनं, नासिकया घ्राणं, त्वचा स्पर्शनञ्च इति। तर्हि कमलपत्राक्ष सौते इति आह्वानं सौतिमुनेः पवित्रतां बोधयति, न तु शारीरिकसौन्दर्यं। कमलपत्राक्षाय सौतये नमः। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः।